महासवेः यथेषान्तदेवाः पुष्पवृष्टिपदो दिवे स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये द्वितीयः जगदम्बार्पणमस्तु ॐ नमश्चण्डिकायै ॐ ऋषिर्वाच निहन्यमानन्दसैन्यमवलोक्य महासुरः सेनानीश्चक्षुरः कोपाजयो योद्धुमदाम्बिकां सदेवीं शरवर्षेण ववर्षसमरेसुरः यदा मेरुगृहे शृङ्गन्धोजवर्षेण दोजदः तस्य चित्वा ततो देवी लीलये वज्रोत्करान् जघानदुर्गान् बाणैर्गिन्दानन्दैव वाजनां चिच्छेदजधनुस्तद्योधृण्डादसमुच्छ्रितम् विव्याददेव गात्रेषु छिन्नधन्वानमाशुकैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यदावददान् देवीं खड्गधर्मधरोचरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धने आजगानपदे सर्वे दैवेमप्यदिवेगवान् तस्याः खड्गोपजं प्राप्य बभालद्रुपनन्दर ततो जग्राह शूलौ सगोपादरुणलोचनः चिक्षेपजतस्तत्त्वभद्रकाल्या महासुरः जाज्वल्यमानं तेजोभिरभिबिम्बमिमाम्बरात् दृष्ट्वा तदा पदच्छूलं देवी शूलममुञ्चत तेन तच्छददानीतं शूलं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य जमोपतौ आजगामगजारूढश्चामरस्त्रिदशार्दनः सोऽपि मोनाथ देव्यास्तामम्बिकाद्रुतं हुङ्काराभेदां भूमोपादयामास निष्प्रभां भग्नां शक्तिन्यपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेपजामरशूलं बाणैस्तदभिसाच्छनद तदसिंहस्तपत्पत्यगजकुम्भान्तरे स्थितः बाहुयुद्धेन युधेनोच्चैत्रदिशारिणा युध्यमानो तदस्तौ तदस्मानागान्महीङ्गतो युधादेत सौरब्धो प्रहारेरिदारुणैः ततो वेगात्मपुत्पत्य निपत्य मृगारिणा परप्रहारेण शिरश्चामरस्य पृथक्कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिरगतः दन्तपष्टितलयश्चैव करालश्च निपातितः देवी वृद्धा गदापातैश्चूर्णयामाशुजोद्धतम् बाष्कलम्बिन्नि बालेन बाणैस्ताम्रन्दधान्तकम् उग्रास्यमुग्रवीर्यम् च तदेव च महाहनम् त्रिनेत्राडत्रिशूलेन जघान परमेश्वरी बिडालस्याशनाकायात्पादयामास वै शिरः दुर्धरम् दुर्मुखम् जोघोषणेन निनयमक्षयम् एवं संक्षेयमाणे दुधुदैन्ये महिषासुरः माहिलेण स्वरूपेण त्रासयामास दान्गणान् कांशित्तुण्डप्रहारेण खुरक्षेपैः सुधापरान् लाङ्गूलदाडितांश्चान्यान् शृङ्गाभ्यान् विदारितान् वेगेन कांशितपरान्नादेन भ्रमणेन च निःश्वासभवनेनान्यान् बाधयामास भूतले निपात्य प्रमदानेकमभ्यदापदसोदरः सिंहं हन्तुं महादेव्या कोपञ्चक्रे तदोऽम्बिका सोऽपि गोपान् महावीर्यः कुरक्षुण्णमहेकरः शृङ्गाभ्यां पर्वतानुच्चाञ्जक्षेपजननाद च वेगभ्रमणविक्षुण्णामहेतस्य विषेदत लाङ्गूलेन हदश्चाब्दिप्लावयामास सर्वतः रुदशृङ्गविभिन्नाश्च खण्डं खण्डय्योर्घनाः श्वासानिलास्ता शतशोनिपेतरुणभसोचलाः इति क्रोधसमात्मातमापदन्तं महासुरं दृष्ट्वा राजन्द्रिका कोपं तद्वधाय तदाकरोत् साक्षिर्वादस्य वेपाषन्दं भवन्त महासुरं तत्याजमाहिषौरोपं सोऽपि बद्धो महामृते तदसिंहो भवत्सद्यो यावत् तस्याम्बिकाशिरः चिनत्यदावत् पुरुषः खड्गपाणिरदृश्यत तत एवाच पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः स्वभून्महागजः करेण च महासिंहन्दं च कर्षजकर्षज कर्षदस्तु करं देवी खड्गेन जलक्रन्दत ततो महासुरो भूयो माहिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिका पारमुत्तमं पपो पुनः पुनश्चैव जहासारुणलोचना ननर्दजासुरस्वापि बलवीर्यमलोद्धतः विषाणाभ्यादिक्षेपचण्डिकां प्रतिबोधरान् साजतान् प्रेतांस्तेन चूर्णयन्ते सरोत्करैः उवाचदम्बदोद्धूतमुखराकाकुलाक्षरम् देव्युवाच गर्जगर्जक्षणं मूढपदयावत्पिबाम्यहं मया त्वयहते त्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्त्यधारूढातं महाद्रवं पादेनाक्रम्य कण्ठे च शूलेनैनमदाडयत ततः स्वविपदाक्रान्तस्तया निजमुखात्तदा अर्धनिष्क्रान्ते वासेद्देव्या वीरेण संवृतः अर्धनिष्क्रान्ते वासो युध्यमानो महासुरः तया महासुरा देव्या शिरश्चित्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यन्ननाशतत प्रहर्षञ्च परञ्जग्मुः सकला देवतागणाः तुष्टविस्तां सरा देवी उषा दिव्यैर्महर्षिभिः जगुरगन्धर्वपतयो ननृतश्चाप्सरोगणाः स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये तृतीयः जगदम्बार्पणमस्तु ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच शक्रादयश्रवणानि हृदयति वीर्ये तस्मिन् दुरात्मनिधुरार्बले देव्या तान् दृष्ट्वा प्रणतनं रशिरोदरां सा वाग्भिप्रहर्षपलकोद्गमचारुदेहाः
देव्या जजातदमिदं जगदात्मशक्त्या निश्चेषदेव गणशक्तिसमूहमूर्त्या ताम्बिकाखिलदेवमहर्षगोत्यां भक्त्यानदात्मविददाति शुभानदानः यस्या प्रभावमुदलं भगवानन्दो ब्रह्मा हरत्न हि भक्तमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय च शुभभयस्य मतिं करोतु या श्रीस्मयो च कृतिनां भुवनेश्वरलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सदाङ्कुलजनप्रभवस्य लज्जातान्त्वानदात्मपरिपालय देवि विश्वम् किं वर्णयावदवरूपमचिन्तमेतत् किञ्चातिवेरमसुरक्षयकानि भूरि किञ्चाहवेशरदानि दवादितानि सर्वेषु देवसुरदेवगणादिकेषु हेतुः समस्तजगदान् त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपार सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्वमाद्या यस्याः समस्तसुहृदा समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा सवै पितृगणस्य तृप्तिहेतुरुच्चारसेतुमते वदने स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रतात्वमभ्यस्यसे सुनियतेन्द्रियदत्तदारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासदा भगवती परमाहि देवी शब्दात्मिका सुविमलर्जलान्निधानमुद्गीतरम्यपदपाठपदाञ्च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगदां परमार्थिहन्त्री मेधादेविदाखिलदात्रधारा दुर्गादिदुर्गभवधारणौरसङ्गा श्रीकैटभारिहृदयेककृतादिवासा गौरी त्वमेव शिवमौलिवृतप्रतिष्ठा ईषत्सहासमलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमात्तरुषादधापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तदेव कुपितं प्रकृतेकालमुद्यच्छलासदृजच्छवियन्न सद्यः प्राणान्मुमोचमैजस्तदेव चित्रं कैर्दीप्यते कविदान्तकदर्शनेन देवि प्रसीद परमा भवति भवाय सद्यो विनाशयति कोपवति कुलानि विज्ञातमेतदधुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां देशां यशां सृजति धर्मवर्गः धन्यास्तेव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्यानि देवि सकलानि सदैव कर्माण्यत्यादुलः प्रतिदिनं सुकृते करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रये विफलदाननुदेवि तेन दुर्गे स्मृता हरतिभीतिमशेषजन्तो स्वस्थे स्मृता मतिमतीव शुभान् ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदा त्रयत्ता येभिर्हतैर्जगतुपैतु सुखं दधैते कुर्वन्तु नाम नरकाय जराय पापं सङ्ग्राममृत्युमधिकं यदिवं प्रयान्तु मत्वेति नूनमहितान् विहंसि देवी दृष्ट्वैव किन्न भवति प्रकरोति भस्म सर्वासुरानर्षयत्प्रहिनोशस्त्रं लोकान् प्रयान्त्रिपवोऽपि हिजस्त्रभूता इत्थं मतिर्भवति ते शुभतेति साध्वी खड्गप्रभानिकरविस्फुरणे स्तुतोग्रे शूलाकरकान्तिनिवहेन यन्नागता विलयमं शमयन्तु खण्डयोग्यानन्तव विलोकयतान्तते तत् दुर्वृत्तवृत्तशमनं तव देविशेलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृदेव पराक्रमाणां वैरिष्वविप्रकटितैव दया त्वयेत्थं केनोपमा भवतदेस्य पराक्रमस्य रूपं च शत्रुभयकार्यति हारिकुत्र चित्ते कृपासमरणिष्ठुरता च दृष्टा त्वय्येव देव वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा नेतादिमौरिपुगणाभयमप्यपास्तु अस्माकमुन्मदसुरारिभवन्नमस्ते शूलेन पाहि नो देवि पाहि खड्गेन जाम्बिके घण्टास्वनेन नः पाहि चापज्यानि स्वनेन च प्राच्यान् रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि जात्यर्थघोराणि तैरक्षास्मान् सदा भुवन् खड्गशूलगदादीनि यानि शास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगदान्धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैः स्तुतिर्दिव्यैर्धूपैः सुधूपिता प्राह प्रसादसुमुखे समस्तान् प्रणदान् सुरान् देव्युवाच व्रियतान् त्रिदशा सर्वे तस्मत्तोऽभिवाञ्छितम् देवाऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयन्निह दश्यतुरस्माकं महिषासुरः यदि चापि वरोदेयस्त्वयास्माकं महेश्वरी संस्मृता त्वन्नो हिंसेथाः परमापदः यश्च मर्त्यस्तवैरेभिस्वांस्तोष्यत्यमलारणे तस्य वित्तर्थिविभवेर्धनरारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके ऋषिरुवाच इति प्रसाददा देवैर्जगत्
जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाले बभूवान्तर्हिता नृपा इत्येतत्कथितं भूमसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरे देहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मयाख्यातं यथावत् कथयामि ते ह्रीं ॐ स्वस्ति श्रीमार्कण्डेय पुराणे सूर्यधावरणिके मन्वन्तरे देवी महात्म्ये चतुर्थः जगदम्बार्पणमस्तु ॐ नमः चण्डिकायै ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृदामदबलाश्रयात् तावेव सूर्यतां तत्त्वदधिकारं तथेन्दवं कौबेरमथयाम्यं च चक्रादे वरुणस्य च तावेव पवनर्थिं च चक्रुदर्वह्नि कर्म च ततो देवा विनर्धूता भ्रष्टराज्याः पराजिताः हृदाधिकारास्त्रिजास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्य पराजितां तयास्माकं वरो दत्तो यथावत्सु स्मृताखिलाः भवतान्नागरिष्यामि दक्षिणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तन्नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रदुष्टुवुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सददन्नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्पदां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्द्रूपिण्यै सुखायै सददन्नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै गुरुमो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सददन्नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायै निशब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु दन्तस्यै व्याप्यै देव्यै नमो नमः चितरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरैः पूर्वमभीष्टसंज्ञयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिसन्तु जापदः या साम्प्रदञ्जोत्थतदैत्यदापितैरस्माभिरीशा च सुरेर्नमस्यते या च स्मृता तत्क्षणमेव हन्तिनः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्यायोतो ये जाह्नव्यान् प्रपणन्दन सा प्रवीतान् सुरान् सुभ्योर्भवद्भिः स्तूयते
भद्रका शरीरकोशश्चास्या समुद्भूता प्रवीक्षिव स्तोत्रं ममैतत्क्रियते शुम्भदैत्य निराकृतैः देवैः समेतैः समरेण शुम्भेन पराजितैः शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकेषु समस्तेषु ततो लोकेषु गीयते तस्यामि निर्गदायान्तु कृष्णा भूत्सापि पार्वती कालिकेषु समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यो शुम्भयोः ताभ्यां शुम्भाय चाख्याता सा देवतमनोहरा काप्यास्ते श्रीमहाराज भासयन्ति हिमाचलं नैव तादृक्वजद्रूपं दृष्टं केन जुत्तमं न्यायतां कापि लो देवी गृह्यतां चासुरेश्वर श्रीरत्नमतिचार्वङ्गे द्योतयन्ते दिशत्विषा सा तु तिष्ठति दैत्येन तां भवान् द्रष्टुमर्हति यानि रत्नानि मनोयोगजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजातदृश्चायं तथैवोच्चैश्रवाहयः विमानं हंससंयुक्तमेतत् तिष्ठति तेऽङ्गने रत्नभूतमिहानीतं यदासीत् वेधुलोद्भुतं निधिरेश महापद्मसमानीतो धनेश्वरात् किञ्जल्गिरीन्द्रोजाब्धिर्मालामम्लानपङ्कजां छत्रं देवारुणङ्गेः काञ्चनस्रावितिष्ठते तथा योऽस्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तदानामशक्तिरेशत्वया हृदा पायस्थलिराजस्य भ्रातस्थो परिग्रहे निशुम्भस्याब्धजाता समस्तारत्नजातयः वह्निरपि तोदुभ्यमग्निशोचेजवाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेजा कल्याणी त्वया कस्मान् न गृह्यते ऋषिर्वाच निशम्येतविशुम्भसजनमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेत् वक्तव्या सा गत्वा वचनान् मम यथा याभ्ये सम्प्रीत्या तथा कार्यं त्वया लघु सदत्र गत्वा यत्रास्ते शैलोद्ये यदशोभने ताञ्चदेवी ततः प्राहलक्ष्णं मथुर्यागिरा दूतो उवाच देवी दैत्येश्वरः शुम्भत्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहदाज्ञः सर्वादयस्तदा देवयोनिषु निर्जिताखिलदैत्यार्यसेदाः शृणुष्वदतु मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यानि शेषतः तथैव गतिरत्नं च हृतं देवेन्द्रवाहरं क्षीरोतमथुनोद्भूतमश्वरत्नं ममामरैः उच्चैः श्रवसंज्ञं तत्प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु वर्गेषु रत्नभूतानि भूतानि तानि मय्येव शोभने त्रिरत्नभूतान् तान् देवि लोके मन्यामहे वयं सात्वमस्मान्भागच्छेदो रत्नभुजो वयं मां वा ममानुजं वा विनुशुम्भमुरविक्रमं भजत्तञ्जलापाङ्गरत्नभूता वै यतः परमेश्वर्यमदनं प्राप्स्यते मत्परिग्रहात् एतद्बुद्ध्यादमालोच्य मत्परिग्रहां प्रजा ऋषिर्वाच इत्युक्ता सा देवी गम्भीरान्तस्मृतायो दुर्गा भगवती भद्राय एदन्धारिते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् मयोदितं त्रैलोक्याधिपतिशुम्भो निशुम्भश्चापितादृशः किं तत्र यत् प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वा प्रतिज्ञाया कृता परा यो माञ्चेति सङ्ग्रामे यो मे द्रव्यमोहति यो मे प्रतिफलो लोके स मे भर्ता भविष्यति तदा गच्छति शुम्भोऽत्र शुम्भो वा महाबलः माञ्चित्वा किञ्चरेणादर्वाणि गृह्णाति मे लघु दूत उवाच अवलिप्तादमैवं त्वं देवि प्रोहिमाकृतः त्रैलोक्येकः पुमांस्थिते नगरे शुम्भरिशुम्भयोः अन्येषां दैत्यानां सर्वे देवानवै युधे तिष्ठन्ति सम्मुखे देवी किं पुनस्ते त्वमेकः इन्द्राद्या सकला देवास्तुरेषां संयुगे शुम्भादीनां कथन्तेषां स्त्रीप्रियासितसम्मुखं सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भरिशुम्भयोः केशाकर्षणनिर्भूतगौरवामागमिष्यति देवी वाच एवमेतत्परि शुम्भोऽनुशुम्भश्चापितादृशः किं करोमि प्रतिज्ञामे यथा लोचितापरा सत्त्वं गच्छ मयोक्तं ते तत्सर्वमादृतः तदा चक्ष्वासुरेन्द्राय सुयुक्तं करोतु स्वस्ति श्रीमार्कण्डे पुराणे सूर्यधावरणे मन्वन्तरे देवी माहात्म्ये पञ्चमहाजगदम्बार्पणमस्तु ॐ नमश्चण्डिकायै ऋषुरुवाच इत्याकर्ण्यमजो देव्या सुदूतमरिपूर्तः समाजश्च समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्या दुररार्दतः सक्रोधः प्रादैत्यानामधिबन्धो मृलोचनं हेधो मृलोचनाशुत्वंसदेन परिवारतः तामानेव दुष्टाकेशाकर्षणविफलां तत्परित्राणः कश्चिदिवोत्तिष्ठते परः सहन्तव्यो रोवापि यक्षो गन्धर्व एव वा ऋषिर्वाच तेनाज्ञप्तस्ततः शीघ्रं सदैत्योऽधो मृलोचनः हृदश्चेष्ट्यादहस्राणामृतानामृतञ्जयो सदृष्ट्वा तां ततो देवी दुहिना जलसमुचितां जगादोच्चैः प्रयाहेति मूलं शुम्भरिशुम्भयोः न चेत् प्रीत्यादि भवति मद्भर्तारोपैष्यति ततो बलान्नयामेष केशाकर्षणविफलां देवीवाच दैत्येष्वेण प्रहितो बलवान् बलसंवृतः बलान्नयति मामेव ततः किं ते करोम्यहं ऋषिरुवाच इत्युक्तस्तोऽभ्युतावत्तामसुरोऽधो मृलोचनः हुङ्कारेणैव दम्भद्वाचकानाम्बिका तदा अथ गृह
सैन्यमसुराणां तथाम्बिका उपवर्षदायकैस्तीक्ष्णे तथा शक्तिपरश्वतैः ततोऽधुतजटः कोपात् कृत्वा नादौ सुभैरवम् पपादासुरसेनायां सिंहो देव्या स्ववाहनः काञ्चित् करप्रहारेण दैत्यानास्तेन जापरान् आक्रान्त्याचारेणान्याजघातमहासुरान् केषाञ्चित् पाडयामासखेः कोष्ठानकेसरे तथा दलप्रहारेण शिरांसि कृतवान् पृथक् पिच्छिन्नबाहुजरचक्रदात्येन तथा परे उपभोजरङ्गोष्ठादन्येषान् दुदकेतरः क्षणेन तत्फलं सर्वं क्षेणीतं महात्मना तेन केसरिणा देव्या वाहनेनादिकोपिना श्रुत्वा तमसुरं देव्या निहतन्धो मृलोचनं बलं जक्षेदं कृत्सन् देवी केसरिणा ददः शुकोपदेत्याधिपतिशुम्भस्फुरिदाधरः आज्ञापयामास युधौ चण्डमुण्डो महाधरौ हे चण्ड हे मुण्डबलैर्भोभे परिवारो तत्र गच्छत गत्वा साधमानेताल्लभो केशेष्वावृषवत्वा वा यदि वत्संशयो युधे तदा शेषायुधे सर्वे सुरे विनिहन्यतां तस्यां हलायां दुष्टायां संवेज विनिपादिते शीघ्रमागम्यतां मत्वा गृहीत्वा तामथाम्बिकां स्वस्ति श्रीमार्कण्डेय पुराणे सूर्यधावरगे मन्वन्तरे देवी माहात्म्ये षष्ठः जगदम्बार्पणमस्तु ॐ नमश्चण्डिकायै ऋषिरुवाच आज्ञप्तास्ते ततो दैत्या चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायुरभ्युदितायुधाः चतुर्हस्ते ततो देवीमीशत्तासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्टजापासितास्तथान्ये तत्समीपगाः ततः कोपञ्चकारोच्चैरम्बिका दानरेन् प्रति कोपेन जास्यावदनं मशीवरणमभूत् तदा भ्रुकुटीकुटिलात्तस्या ललाटफलकाधृतं काले करालवदना विनिष्क्रान्तासिभाषिणी विचित्रखड्वाङ्गधरा नरमाला विभूषणा दीपिधर्मपरिधाना शुष्कमांसादिभैरवा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापूरदरिङ्मुखा सा वेगेनाभिपतिता खादयन्ते महासुरान् सैन्ये तत्र सुरारेणामभक्षय